तुलसी श्रीमहादेवी नमः पङ्कजधारिणी। शिरो मे तुलसी पातु फालं पातु यशस्विनी। दृशौ मे पद्मनयना श्रीसखी श्रवणे मम। घ्राणं पातु सुगन्धा मे मुखं च सुमुखी मम। जिह्वा मे पातु शुभदा कण्ठं विद्यामयी मम। स्कन्धौ कल्हारिणी पातु हृदयं विष्णुवल्लभा। पुण्यदा मे पातु मध्यं नाभिं सौभाग्यदायिनी। कटिं कुण्डलिनी पातु उरु नारदवन्दिता। जननी जानुनी पातु जङ्घे सकलवन्दिता। नारायणप्रिया पादौ सर्वाङ्गं सर्वरक्षिणी। सङ्कटे विषमे दुर्गे भये वादे महाहवे। नित्यं हि सन्ध्ययोः पातु तुलसी सर्वतः सदा। इतीदं परमं गुह्यं तुलस्याः कवचामृतं। मर्त्यानाममृतार्धाय भीतानामभयाय च। मोक्षाय च मुमुक्षूणां ध्यायिनां ध्यानयोगकृत्। वशया वस्य कामानां विद्यायै वेदवादिनां। द्रविणाय दरिद्राणां पापीनां पापशान्तये। अन्नयक्षुधितानां च स्वर्गाय स्वर्गमिच्छताम्। पशव्यं पशुकामानां पुत्रदं पुत्रकाङ्क्षिणां। राध्याय भ्रष्टराध्यानां शान्तानां च शान्तये। भक्त्यर्थं विष्णुभक्तानां विष्णौ सर्वान्तरात्मनि। जाप्यं त्रिवर्गसिद्ध्यर्थं गृहस्थेन विशेषतः। उद्यन्तं चण्डकिरणमुपस्थाय कृताञ्जलिः। तुलसीकानने तिष्ठान्नासीनो वाजपेदिदं। सर्वान् कामानवाप्नोति तथैव मम सन्निधिं। मम प्रियकरं नित्यं हरिभक्तिविवर्धनं। यास्यान्मृतप्रजा नारी तस्या अङ्गं प्रमार्जयेत्। सा पुत्रं लभते दीर्घजीविनं चाप्यरोगिणं। वन्ध्याया मार्जयेदङ्गं कुशैर्मन्त्रेण साधकः। सापि संवत्सरादेव गर्भं धत्ते मनोहरम्। अस्वर्थे राजवस्यार्धी जपेदग्नेः सुरूपभाक्। फलासमूले विद्यार्थी तेजोर्ध्यभिमुखो रवेः। कन्यार्थी चण्डिकागेः शत्रुहत्यै गृहे मम। श्रीकामो विष्णुगेहे च उद्याने श्रीवशा भवेत्। किमत्र बहुनोक्तेन शृणु सैन्येश तत्त्वतः। यं यं काममभिध्यायेत्तं तं प्राप्नोत्य संशयं। मम गेहगतस्त्वन्तु तारकस्य वधेच्छया। जपन् स्तोत्रं च कवचं तुलसीगतमानसः। मण्डलात्तारकं हन्ता भविष्यसि न संशयः। इति श्रीब्रह्माण्डपुराणे तुलसीमाहात्म्ये तुलसीकवचं सम्पूर्णम्।